श्रीरघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम्। महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम्। लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा। बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम्। श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम्। महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम्। लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा। बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकं भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम्। श्रीरघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम्। महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम्। लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा। बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम्
भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम्
रघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं
दर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनकेतनं
रघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं
भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनकेतनं
रघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं
प्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनकेतनं
रघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं
पदाब्जनिकेतनं शरण्यभक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यभक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं
पदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं
पदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं
रघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामं ग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं
प्रदाब्जनिकेतनं शरण्यभक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुततमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसान्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनम् सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम् श्रीरघुराजपदाब्जनिकेतनं शरण्यं भक्तजनप्रियदर्शनं दीनदयालं कृपालुमनुत्तमं हनुमन्तं प्रणमामि सततम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजवानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनिगर्भसम्भूतं कपिशं भक्तवत्सलं रामदूतं महावीरं हनुमन्तं नमाम्यहम् महाबलपराक्रमं राक्षसानन्तकरं प्रभुं सीताशोकविनाशनं लक्ष्मणप्राणदायकम् लङ्कार्णवतरं वीरं सर्वशत्रुविनाशनं सुग्रीवसचिवधीरं रामकार्यरतं सदा बुद्धिहीनतनुजानां ज्ञानिनामग्रगण्यकम् भक्ताभीष्टप्रदातारं हनुमन्तं नमाम्यहम्